ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवभूतोदैषभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यातैष शिवतमा शिवम् बभोमते धनुः शिवाशरव्या यातवतया नो रुद्रमृडया याते रुद्रशिवा तनोरघोरापापनाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः यामिषम् गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रताम् कुरुमाहि पुंसेः पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगद यक्ष्मकम् सुमना असत् अभ्यवोचदधि भक्ता प्रथमो दैव्याभिषक् अहेगश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रस्व मङ्गलः एते वागुम् रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशाकम् हेण धीमहे असौ यो वसत्पतिनीलग्रीवो विलोहितः उतैनम् गोपा अदृशन्नदृशन्नुदहार्यः उतैनम् विश्वा भूतानि स दृष्टो मृणयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेधुषे अथो ये अस्य सत्त्वानोऽहम् तेभ्योऽकरम् नमः प्रमुञ्च धन्वनस्त्वमुभयो रात्रियोद्याम् याश्च ते हस्त इषवः पराता भगवो वप अपतत्य धनुस्त्वगम् सहस्राक्षशुतेषुधे निषेर्यशल्यानाम् मुखा शिवो नः सुमना भव विद्यम् धनुः कपर्दिनो विशल्यो बाणभागुम् उत अनेशन्नस्येषव आभुरस्य निषङ्गतिः याते हेतिर्मेधुष्टमहस्ते बभोवते धनुः त्वयास्मान्विश्वतत्त्वमयक्ष्मया परिद्भुजा नमस्ते अस्वायुधाय नाततताय धृष्णवे उहाभ्यामुतते नमो बाहुभ्याम् तव धन्वने परिते धन्वनो हेतिरस्मान् ऋणक्व विश्वतः अथो यिषुभिस्तवारे अस्मन्निधे हितम् नमस्ते अस्तु भगवन्विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशाम् च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः सत्पिञ्जराय द्विषेमते पथीनाम् पतये नमो नमो बभ्रुषाय विन्द्याभिनेन्नानाम् पतये नमो नमो हरिकेशायोपवीतिने पुष्टानाम् पतये नमो नमो भवस्य हेत्यैरगताम् पतये नमो नमो रुद्राय तथा विनेक्षेत्राणाम् पतये नमो नमः सोतायाहम् जायवनानाम् पतये नमो नमो रोहिताय स्थपतये वृक्षाणाम् पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो नमो भुवन्तये वारिवत्सृतायौषधि पतये नमो नम उच्चैर्घोषायाक्रन्दयते मत्तीनाम् पतये नमो नमः कृष्णवीताय धावते सत्त्वनाम् पतये नमः
నమస్తహమానాయనిం వ్యాధినాం వ్యాధినీతాం పతయే నమో నమః కకుభాయ నిషంగినే సేనానాం పతయే నమో నమో నిషంగిన ఇషుధిమతే దుఃఖరాణాం పతయే నమో నమో వంచతే పరివంచతే సాయోనాం పతయే నమో నమో నిచేరవే పరిచరాయారణ్యానాం పతయే నమో నమస్కృకాభ్యో నిఘాగం సద్భ్యోష్ణతాం పతయే నమో నమోసి మధ్యో నక్తంచరద్భ్య ప్రకృంతానాం పతయే నమో నమ ఉష్ణేషిణే గిరిచరాయ కులుంచానాం పతయే నమో నమ ఇషుమద్భ్యో ధన్వామిభ్యశ్చ భో నమో నమ ఆదన్వానేభ్య ప్రతిదధానేభ్యశ్చ భో నమో నమ ఆయచ్చద్భ్యో విసృజద్భ్య భ్యశ్చ భో నమో నమ స్వపద్భ్యో జాగ్రద్భ్యశ్చ భో నమో నమ తిష్ఠద్భ్యో ధావద్భ్యశ్చ భో నమో నమ సభాభ్యః సభాపతిభ్యశ్చ భో నమో నమ అశ్వేభ్యోస్వపదిభ్యశ్చ భో నమః వ్యాధినేభ్యో విరిధ్యంతేభ్యశ్చ భో నమో నమ ఉగణాభ్యస్త్రగంహతేభ్యశ్చ భో నమో నమ గ్రత్తేభ్యో గ్రత్తపతిభ్యశ్చ భో నమో నమ వ్రాతేభ్యో వ్రాతపతిభ్యశ్చ భో నమో నమ గణేభ్యో గణపతిభ్యశ్చ భో నమో నమ విరూపేభ్యో విశ్వరూపేభ్యశ్చ భో నమో నమ మహద్భ్యః క్షుల్లకేభ్యశ్చ భో నమో నమ రథిభ్యో రథేభ్యశ్చ భో నమో నమ రథేభ్యో రథపతిభ్యశ్చ భో నమో నమ సేనాభ్యస్తేనానిభ్యశ్చ భో నమో నమ క్షత్రభ్యః సంగ్రహేతృభ్యశ్చ భో నమో నమస్తక్షభ్యో రథకారేభ్యశ్చ భో నమో నమ కులాలేభ్యః కర్మారేభ్య భో నమో నమ పుంజిష్టేభ్యో నిషాదేభ్యశ్చ భో నమో నమ ఇషకృద్భ్యో ధన్వకృద్భ్యశ్చ భో నమో నమ మృగయుభ్యశ్వనిభ్యశ్చ భో నమో నమ స్వభ్యశ్వపదిభ్యశ్చ భో నమ నమో భవాయ చ రుద్రాయ చ నమః శర్వాయ చ పశుపతయే చ నమో నీలగ్రీవాయ చ శితికంఠాయ చ నమః కపర్దినే చ వ్యుక్తకేశాయ చ నమః సహస్రాక్షాయ చ గతధన్వనే చ నమో గిరిశాయ చ దివిభిష్టాయ చ నమో మేధుష్టమాయ చేషుమతే చ నమో హ్రస్వాయ చ వామనాయ చ నమో బృహతే చ వర్షీయ చ నమో వృద్ధాయ చ సంవృద్ధ్వనే చ నమో అగ్ర్యాయ చ ప్రథమాయ చ నమ ఆశవే చాధిరాయ చ నమ శీఘ్రియాయ చ శేభ్యాయ చ నమ ఓర్వ్యాయ చ వత్స్మన్యాయ చ నమ స్రోతస్యాయ చ ద్వేత్యాయ చ నమో జ్యేష్ఠాయ చ కనిష్ఠాయ చ నమః పూర్వజాయ చ పరజాయ చ నమో మధ్యమాయ చ పగల్భాయ చ నమో జఘన్యాయ చ బుధ్నియాయ చ నమః రథేభ్యశ్చ భో నమో నమ రథేభ్యో రథపతిభ్యశ్చ భో నమో నమస్తేనాభ్యస్తేనానిభ్యశ్చ భో నమో నమః క్షత్రభ్యః సంగ్రహేతృభ్యశ్చ భో నమో నమస్తక్షభ్యోధకారేభ్యశ్చ భో నమో నమ కులాలేభ్యః కర్మారేభ్యశ్చ భో నమో నమ పుంజిష్టేభ్యో నిషాదేభ్యశ్చ భో నమో నమ ఇషుకృద్భ్యో ధన్వకృద్భ్యశ్చ భో నమో నమ మృగయుభ్యశ్వనిభ్యశ్చ భో నమో నమ స్వభ్యశ్వపదిభ్యశ్చ భో నమః
Namo bhavaya cha rudraya cha namah sharvaya cha pashupataya cha namo nilagrevaya cha shitikanthaya cha namah kapardine cha vyaptakeshaya cha namah sahasrakshaya cha katadhanvane cha namo girishaya cha shibivishtaya cha namo medhushtamaya cha shumate cha namo hrasvaya cha vamanaya cha namo brahate cha varshiyate च नमो वृद्धाय च संवृद्धने च नमो अग्रयाय च प्रथमाय च नम आशवे च गिराय च नम शीघ्रियाय च शेभ्याय च नम ओर्व्याय च वत्मन्याय च नम स्रोतस्याय च द्वेप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरजाय च नमो मध्यमाय च अगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः स्वाध्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लाक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नम श्रवाय च प्रतिश्रवाय च नम आशुषेणाय चाशुरथाय च नम शूराय च वभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्मिने च कवचिने च नम श्रुताय च श्रुतसेनाय च नमो दन्दभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दोताय च प्रहिताय च नमो निषङ्गिने चेषुधिमते च नमः तीक्ष्णेषवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीत्याय च नमः सोऽद्याय च सरस्याय च नमो नाद्याय च वैगन्धाय च नमः कोप्याय च भट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम एभ्रियाय च रप्याय च नमो वाप्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्ते च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेभ्याय च कोल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः शस्याय च फेन्याय च नमः श्रीकृत्याय च प्रवाह्याय च नम इरण्याय च प्रपथ्याय च नमः किगंशिनाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च दृष्ट्याय च नमः स्तल्प्याय च गेह्याय च नमः कात्याय च गह्वरेष्ठाय च नमो हृदय्याय च निवेश्याय च नमः पागुम्भव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमः लाप्याय च लप्याय च नम ओर्व्याय च सोर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमो बगुरमानाय च भिघ्नते च नम आक्षिदते च प्रक्षिदते च नमो वश्चिरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षेणकेभ्यो नमो विजिन्वत्येभ्यो नम आनिर्हतेभ्यो नम आमेभ्य द्रोपे अन्धरस्पदे दरिद्रन्नीलोहिता एषाम् पुरुषाणामेषाम् पशूनाम् माभिर्मा रोमा एषाम् किञ्चन ममत याते रुद्रशिवातनो शिवा विश्वाः भेषजे शिवा रुद्रस्य भेषजे तया नामृत जीवसे
इमागम् रुद्राय तव तेगपर्जिने क्षयद्वीराय प्रभरामहे मतिम् यथा नश्यमसद्विपदे चतुष्पदे विश्वम् पुष्टम् रामे अस्मिन्ननातुरम् मृडनोरुद्रात नामयस्कृधिक्षयद्वीराय नमसा विधेमते यच्छञ्जयोश्च मनोराज च पिता तदस्याम तव रुद्र प्रणीतौ मानो महान्तमुतमानोऽर्भकम् मान उक्षन्तमुतमानवक्षितम् मानवधीः पितरम् मोत मातरम् प्रियामानः तनुवो रुद्ररीरिषः मानः स्वकेतन ये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधेर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पौरुषघ्ने क्षयद्वीराय सुन्नमस्मेते अस्तु रक्षा च नो अधिकदेव ब्रोह्यथा च नः शर्म यच्छद्विवरः स्वहि श्रुतङ्गस्तव संयुवानम् मृगन्न भीममुपहत्नमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः परिणा रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामघवध्यस्तनश्वमेध्वस्त्वकायतनयाय मृडय मेधुष्टमशिवतम शिवो नः सुमना भव परमे वृक्ष आयुधम् निधाय कृत्यम् वसा न आचर पिनाकम् बिभ्रदा गहि विकिरित विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगम् हेतयान्यमस्मन्निव पन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः पापामीशानो भगवः पराचीनामुखाकृभि सहस्राणि सहस्रशो ये रुद्राभिभूम्या तेषाकम् सहस्रयोजने वधन्वानि तन्वसि अस्मिन्महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्चिदिकण्ठाश्चर्वाहक्षमाचराः नीलग्रीवाश्चिदिकण्ठादिवगुम् रुद्रा उपश्रिताः ये वृक्षेषु सत्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथाम् पथिरक्षय ऐलभृतायव्युधः ये तीर्थानि प्रचरन्ति सृकावन्तानि शङ्गिणः य एतावन्तश्च भूयागन्धश्च दिशो रुद्राविदस्थिरे तेषागम् सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्या येऽन्तरिक्षे ये दिवि ये शामन्नम् वातो वर्षविषपस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेचेर्दशो दीचेर्दशोऽर्ध्वास्तेभ्यो नमस्ते नो मृणयन्तु तेयम् विश्वायश्च नाद्वेष्टितम् वाजम् भेदधामि त्र्यम्बकैयजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् भृत्यार्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवनाधिवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हि यस्विषु सुधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वामहेभौ मनसाय रुद्रम् नमोभिर्देवमसुरन्दुरस्य अयम् मे हस्तो भगवान् अयम् मे भगवत्तरः अयम् मे विश्वभेषजोऽयम् शिवाभिमर्शनः
येते सहस्रमयु संपाजा मृत्योमर्त्यायहन्तवे यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो अग्ना विष्णोऽथजोषसे मा बध्वन्तु भाङ्गिरः युम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रथितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे धुश्च मे चित्तम् च माधीतम् च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रम् च मे दक्षश्च मे बलम् च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे धनोश्च मे धर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोगंषि च मे शरीराणि च मे ज्येष्ठ्यम् च माधिपत्यम् च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे देमा च मे महिमा च मे वरिमा च मे प्रथिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धम् च मे वृद्धिश्च मे सत्यम् च मे श्रद्धा च मे धनश्च मे धनम् च मे वशश्च मे त्रिजिश्च मे क्रीडा च मे मोदश्च च मे जातम् च मे जनिष्यमानम् च मे सोक्तम् च मे सुकृतम् च मे वित्तम् च मे वेद्यम् च मे भूतम् च मे भविष्यच्च मे सुखम् च मे सुपथम् च मरुद्धम् च मरुद्धिश्च मे ग्लप्तम् च मे ग्लप्तिश्च मे मतिश्च मे सुमतिश्च मे शम् च मे मयश्च मे प्रियम् च मे नु कामश्च मे कामश्च मे सौमनसश्च मे भद्रम् च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणम् च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वम् च मे महश्च मे संविश्च मे ज्ञातम् च मे गोश्च मे प्रदोश्च मे तीरम् च मे लयश्च मरतम् च मे व्रतम् च मे यक्ष्मम् च मे नामयश्च मे जीवातुश्च मे दीर्घायत्वम् च मे न मित्रम् च मे भयम् च मे सुखम् च मे शयनम् च मे सोषा च मे सुदिनम् च मे ओर्च मे सोनृता च मे पयश्च मे रसश्च मे घृतम् च मे मधु च मे सग्भिश्च मे सपेतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रम् च म औद्भिद्यम् च मे रजश्च मे राजश्च मे पुष्टम् च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भूयश्च मे पूर्णम् च मे पूर्णतरम् च मे क्षितिश्च मे यवाश्च मेऽन्नम् च मे क्षुच्च मे व्रीहयश्च मे यवाश्च मे माषाश्च मे दिराश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मधुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे निवाराश्च मे अस्माद मे मृत्तिकाद मे गिरयश्च मे पर्वताश्च मे शिखताश्च मे वनस्पतयश्च मे हिरण्यम् च मे यश्च मे वीरम् च मे त्रपुश्च मे श्यामम् च मे लोहम् च मे अग्निश्च म आपश्च मे विरुधश्च म औषधयश्च मे गृष्टपत्यम् च मे गृष्टपत्यम् च मे ग्राम्याश्च मे पशवारण्याश्च यज्ञेन कल्पन्ताम् वित्तम् च मे वित्तिश्च मे भूतम् च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मेऽर्थश्च मेमश्च मेतिश्च मे गतिश्च मे
अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पोषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे स्पष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे स्विनौ च म इन्द्रश्च मे मरुदश्च मदिन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवे च मदिन्द्रश्च मे अन्तरिक्षम् च मदिन्द्रश्च मे द्योश्च मदिन्द्रश्च मे दिशश्च मदिन्द्रश्च मे बोद्धा च मदिन्द्रश्च मे प्रजापतिश्च मदिन्द्रश्च मे अगम्भ्यश्च मे रश्मि च मे दाभ्यश्च मेऽधिपतिश्च म उपागम्भ्यश्च मेन्दर्यामश्च म ऐन्द्रवायवश्च मे मैत्रा वरुणश्च माश्विनश्च मे प्रदित्तस्थानश्च मे शुक्रश्च मे मन्थेत माग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुद्रग्रहाश्च मे दिग्राह्या च मैन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे भारद्वाजश्च मे पौष्णश्च मे पार्थिवतश्च मे हारियोजनश्च मे इद्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्ठिजाश्च मे सृजश्च मे दमसाश्च मे ग्रावाणश्च मे स्वरवश्च म उपरवाश्च मे धिषमणे च मे द्रोणकलशश्च मे वायव्यानि च मे गोतभृच्च म आधवनीयश्च म आग्नेध्वं च मे हविर्धानं च मे गृहाश्च मे सदश्च मे पुराणाशाश्च मे वजताश्च मे वभृधश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मेऽर्कश्च मे दौर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दिदिश्च मे दिदिश्च मे ज्योश्च मे शक्वरे रङ्गुलयोधिषश्च मे यज्ञेन कल्पं तामृच्च मे धाम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुतश्च मे व्रतं च मे होरात्रयोर्वृष्ट्या बृह ्रथन्तरे च मे यज्ञेन कल्पेत गर्भाश्च मे वक्षाश्च मे त्र्यविश्च मे त्र्यये च मे दित्यवाच्च मे दित्यौहे च मे पञ्चाविश्च मे पञ्चावे च मे त्रिवत्सश्च मे त्रिवत्सा च मे दुर्यवाच्च मे दुर्यौहे च मे पष्ठवाच्च मे पष्ठौहे च मोक्षा च मे वशा च मर्षभश्च मे वेहश्च मे नड्वाञ्च मे धेनश्च म आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् ज्ञानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताग्रश्रोत्रम् यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविगुंशतिश्च मे त्रयोविगुंशतिश्च मे पञ्चविगुंशतिश्च मे सप्तविगुंशतिश्च मे नवविगुंशतिश्च म एकत्रिगुंशच्च मे त्रयस्त्रिगुंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विगुंशतिश्च मे चतुर्विगुंशतिश्च मे अष्टाविगुंशतिश्च मे द्वात्रिगुंशच्च मे षट्त्रिगुंशच्च मे चत्वारिगुंशच्च मे चतुश्चत्वारिगुंशच्च मे अष्टाचत्वारिगुंशच्च मे वाजश्च प्रथमश्च द्विजश्च क्रतुश्च सुवश्च मूर्धा च व्यष्टिजश्चाङ्गायनश्चाङ्गश्च भौवनश्च भुवनश्चाधिपतिश्च
Ida devahor manar yajnaner prahaspatir hamadani dagamsi sadvishve deva soktavajastu thivima dharma mahigumsir madhumanishye madhujanishye madhubakshyami madhuvadishyami madhumatin deve bhyavajamadhyya dagamsi shtrojenyam manashye bhyastamma deva avanta shobhaye pitaro namadanto Om Shanti Shanti